नमो नमः। आकाशवाण्याः दिल्लीकेन्द्रमिदं संस्कृतसौरभं कार्यक्रमस्यान्तर्गतं श्रूयतां वार्ता यस्य विषयः वेदों में सांस्कृतिक प्रभाव। वार्ताकारोऽहं डॉक्टर योगेन्द्र कुमार शर्मा। वेदो अखिलो धर्ममूलम्। भवन्तः जानन्ति एव वेदार्थानुशीलनाद् ज्ञायते यद् वेदा हि विविधज्ञानविज्ञानराशयाः संस्कृतेराधाररूपाः कर्तव्याकर्तव्यबोधकाः शुभाशुभदर्शकाः जीवनशोन्यायकाः विश्वहितसम्पादकाः आचारसञ्चारकाः सुखशान्तिसाधकाः ज्ञानलोकप्रसारकाः सत्यतायाः शरण्याः कलाप्रेरकाः आशायाः आश्रयाः नैराश्यविनाशकाः चतुर्वर्गाप्तिसोपानस्वरूपाश्च सन्ति। वेदानां महत्त्वविचारचिन्तायां कतिपये अनुपयोगाः पुरतोऽवतिष्ठन्ते। कति वेदाः, किं वेदानां महत्त्वं, किं वेदानां वेदतत्त्वं, किं तत्र विशिष्टं ज्ञानं, किं तेषां व्यावहारिकीम् उपयोगिता, किं वेदाध्ययनस्य जीवने उपयोगित्वं, किं च समस्याबहुले जगति समस्या निराकरणत्वं वेदानां, किं च वेदानां धार्मिकं राजनीतिकं आर्थिकं भाषावैज्ञानिकं ऐतिहासिकं काव्यशास्त्रीयं शास्त्रीयं सामाजिकं सांस्कृतिकं च महत्त्वम् इत्येव अत्र समासतो प्रस्तूयते च। भवन्तः जानन्ति एव संस्कृतं संस्कृतेर्मूलं ज्ञानविज्ञानवारिधिः वेदतत्त्वार्थसञ्जुष्टां लोककरं शिवम्। का नाम संस्कृतिः? परिष्करणं संस्करणं दुरितव्योपहनं दुर्भावदहनं च संस्कृतिरिति। संस्कृतिर्तर्हि जीवनोन्नतिसाधिनी सद्गुणग्राहिणी सत्पथविहारिणी ज्ञानज्योतिप्रचारिणी च। यथा कृषिकर्मणि तृणादिहेयपरिहारेण अभीष्टाङ्कुरादिसंरक्षणं तथैव संस्कृत्याः दुर्भावनिरोधपूर्वकं दुर्गुणदमनपुरःसरं च सद्गुणरत्नसंग्रहोऽनुष्ठीयते। वैदिक संस्कृतिः संस्कृताश्रयाः। वेदेषु धर्मसूत्रेषु उपनिषत्सु दर्शनेषु स्मृतिः ग्रन्थेषु च महता विस्तरेण पुरुषार्थचतुष्टयं कर्तव्याकर्तव्यस्य च विवृतिः रूपस्थाप्यते। वेदेषु अहिंसा सत्यास्तेय ब्रह्मचर्य अपरिग्रहादीनाम् अवश्यकर्तव्यत्वेन निर्देश उपलभ्यते। वेदमूलकमेव उपनिषदादीनाम् अनुशासनम्। उपनिषत्सु आत्मज्ञानं ब्रह्मप्राप्तिर्वा परं कर्तव्यत्वेन निर्दिश्यते। आत्मा वा अरे द्रष्टव्यः श्रोतव्यो मनतव्यो निधिध्यासितव्यः आत्मनि खल्वरे दृष्टे श्रुते मते विज्ञाते इदं सर्वं विदितम्। धर्मस्य स्वरूपं विवेचयता वैशेषिकदर्शनकृतः कणादेन व्यवस्थापितं यद् येन ऐहिकमामुष्मिकञ्च क्षेममासाद्यते स धर्मः। यतो अभ्युदयनिःश्रेयससिद्धिः स धर्मः। ईश्वरास्तित्वम् अनास्तिक्यं धर्मबुद्धिश्चेति संस्कृताश्रयायाः संस्कृतेः वैशिष्ट्यम्। अतएव यजुर्वेदे ईशोपनिषदि च निगद्यते ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् आदि। ब्रह्मसाक्षात्कारः यदि जीवनेऽस्मिन् न स्वीक्रियते तर्हि जीवनस्य नैष्फल्यमेव। ब्रह्मज्ञानेनैव जीवनस्योपयोगित्वम्। इह चेदवेदीदथ सत्यमस्ति न चेदिहावेदीन् महति विनष्टि। भूतेषु भूतेषु विचिन्त्य धीराः प्रेत्यास्मान् लोकाद् मृताः भवन्ति। जीवनेः कर्तव्यनिष्ठता अनासक्तिभावनयाः कर्मणि प्रवृत्तिश्च जीवनश्च साफल्यं दिशति। भगवद्गीतायामपि एतदेव सैद्धान्तिकरूपेण उपदिश्यते। कुर्वन्नेह कर्माणि जीजीविच्छेदशतं समाः कर्मण्येवाधिकारस्ते मा फलेषु कदाचनः मा कर्मफलहेतुर्भूर्मा ते सङ्गोत्स्वकर्मणि। एषैव संस्कृतिर्लोकेषु विश्वबन्धुत्वभावनां जागरयति। समदृष्टसम्पादनेन स्वपरहिताविधेन निवारणद्वारा सार्वभौतिकीं सार्वलौकिकीं जीवनोन्नतिं निदिशन्ति। तत्र वर्तते मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे तत्र को मोहः का शोकः एकत्वमनुपश्यतः यजुर्वेदेति उक्तम्। भौतिकवादे प्रवृत्तिश्चेद मानवस्य तदर्यत् आत्मसाधनं तत्त्वज्ञान अधिगमश्च न कथमपि सम्भाव्यते। भौतिक विषयेष्वनर्निप्तस्यैव तत्त्वज्ञानं सत्यस्य दर्शनञ्च। तत्र वर्तते हिरण्यमयेन पात्रेण सत्यस्यापिहितं मुखं तत्त्वं पूषण्णपवृणुः सत्यधर्माय दृष्टये। जीवनमेतद् यज्ञमयम्
यज्ञस्याश्रयं सर्वाङ्गीणोन्नतिसाधकं जीवनस्य परार्थसाधनेनैव साफल्यम्। तदर्थं परोपकारभावोदयः स्वार्थपरित्यागः त्यागवृत्तित्वं च आवश्यकम्। यज्ञो वै श्रेष्ठतमं कर्म तेन त्यक्तेन भुञ्जीथा मा गृधः कस्यचिन् सिद्धम्। समाजस्य देशस्य राष्ट्रस्य च सर्वविधसमुन्नत्यैः विचारसाम्यं मतैक्यं सामञ्जस्यं चाविष्टम्। विचारसाम्ये एव समवेतं समन्विताः कार्यवृत्तिश्च समानीव आकूति समाना हृदयानिव समानमस्तु वो मनो यथा वः सस्वहासति। पारिवारिकाभ्युदयाय मातृपितृगुरुशुश्रूषा पितृनिर्देशानुसारणं मातृभक्ति पतिपरिचरणं चेष्यते। अनुव्रतः पितुः पुत्रो मात्रा भवतु सम्मना जायापत्ये मधुमतीं वाचं वदतु शान्तिवाम्। उद्यमो अध्यवसाय सततं सत्कृतिनिष्ठत्वं प्रगतिशीलत्वं च साध्यं साधयितुं क्षमते। अजस्रं परिक्रमेण तिग्मदीधतिः तिग्मांशुत्वमापद्यते। एवं लोके निरन्तराध्यायवसाध्यैव सिद्धिः। अतः ऐतरेय ब्राह्मणे चरैवेति चरैवेति इति स्तूयमानेन कविनोदीर्यते चरन् वै मधुविन्दति। चरन् स्वादु मुदुम्बरं सूर्यस्य पश्य श्रेमाणं यो न तन्द्रियते चरन्। लोके जागरूकस्यैव प्रत्युत्पन्नमतेः प्रबुद्धबुद्धेरैव कीर्तिलाभो विभवबलाभश्च श्रमेणैव सौभाग्यवाप्तिः सदाचारेणैव जीवनस्य सर्वविधोत्कर्षः। एवमेव जीवने सदाचारस्य सद्वृत्त्यवस्य महत्वावश्यकता। सदाचारेण परिपूतं जीवनमैहिकमास्मिकं च फलं प्राप्तुं शक्नोति। आचारहीनस्य सर्वशास्त्रस्य अवगमो निष्फलः एव। सद्वृत्त्यस्यैव सम्यक् दृष्टित्वं सम्यक् बोधश्च आचारः परमो धर्मः श्रुत्युक्त तस्मात् एव च। तस्मादस्मिन् सदा युक्तो नित्यं स्यादात्वान् द्विजः। लोके विषयासक्तिः मानव विनाशकारिणी गृतप्रदीप्तो वह्निरिव विषयो उपभोगो दोषायै प्रवर्तते। अतो विषयासक्तिर्हेतोपेक्षया च न जातु कामः कामानामुपभोगेन साम्यति। हविषा कृष्णवर्त्मेव भूय एवाभिवर्धते। मातृपितृगुरुशुश्रुता सन्ततं कल्याणकारिणी सा चतुर्विद्यां श्रियमावश्यति। अतएव मनुना संस्तूयते अभिवादनशीलस्य नित्यं वृद्धोपसेविना चत्वारि तस्य वर्धन्ते आयुर्विद्या यशोबलम्। एवमेव संस्कृतेर्महत्त्वसन्दर्भे संस्कृतिरेवेषां चेतः प्रसादयति। दुर्भावान् दमयते दुर्गुणान् दारयति। पापान्यपाकुरुते दुःखद्वन्द्वानि दहति। ज्ञानज्योतिर्ज्वलयति अविद्यां तामुपहन्ति। मूर्ति भावयति सुखं साधयति धृतिं धारयति च। सन्दर्भे अस्मिन् कपिलस्य उद्बोधनं वर्तते। सत्य अहिंसा गुणैः श्रेष्ठा विश्वबन्धुर्शिक्षिका विश्वशान्तिर्सुखाधात्री भारतीया हि संस्कृतिः। अस्माकं भारतीयसंस्कृतेः काश्चन मुख्याः विशेषाः तत्र वर्तते। तेषु प्रामुख्यं धर्मप्राधान्यं। मानवेषु धर्मप्राधान्यमेव तान् व्यवच्छेदयति पशुभ्यः। अत उक्तं धर्मो हि तेषाम् अधिको विशेषो धर्मेण हीनः पशुभिः समानाः। तदैव तत्र द्वितीया वर्तते आध्यात्मिकी भावना। अनन्तरेण पारलौकिकी भावना। तदनन्तरं कर्मवादः। तदनन्तरं पुनर्जन्मवादः। तदनन्तरं मोक्षः। सन्दर्भे अस्मिन् मोक्षवाप्ति परमः पुरुषार्थः। मोक्षम् अधिगम्यः न च पुनरावर्तन्ते मुनयः। केषाञ्चित् मतेन नियत्कालं निःश्रेयसुखम् उपभुज्य तेषाप्यन्तर्वर्तन्तः इति ज्ञानाग्निना सर्वकर्मप्रदाये मोक्षवाप्तिर्भवतीति। तदैव श्रुतीनां प्रामाण्यं। वेदाश्चत्वारः स्वतः प्रामाण्यस्वरूपाः ग्रन्थाः। अन्ये तु तन्मूलकं प्रामाण्यं लभन्ते तस्ते परतः प्रमाणरूपाः श्रुत्युक्तदिशाः। कर्मानुष्ठानेन श्रेयो वाप्तिस्तदन्याश्च आचरेण दुःखाधिगमश्च। यज्ञस्य महत्त्वम्। सर्वैरैव जनैः पञ्चजनाः पञ्चयज्ञाः दैनिककर्तव्यात्वेन अनुष्ठेयाः। यज्ञानुष्ठेनानन्त आत्मप्रसादनं देवप्रसादनं चोभयं क्रियते। पञ्चयज्ञाः सन्ति ब्रह्मयज्ञः सन्ध्योपासनम् ईश्वरोपासनं च। देवयज्ञः दैनिक यागस्य आवश्यकता कर्तव्यता। पितृयज्ञः मातुपितुश्च सततं परिचर्याः तयोराज्ञापालनं च। बलिर्वैश्वदेवयज्ञः परिपक्वस्य भोजनस्य नाशेन मनःपूर्वकम् आगनावहूति कीटादिभ्यो अन्नप्रदानं च। अतिथियज्ञः अतिथिदेवो भव इति शास्त्रमनुसृत्य अतिथीनां शुश्रूषा सत्करणं च।
एवमेव वयं सन्दर्भे अस्मिन् ज्ञातुं शक्नुमः। अस्तु, साम्प्रतं भवद्भिः श्रुतं संस्कृतसौरभं कार्यक्रमस्य अस्य विषयः आसीत् वेदों में सांस्कृतिक प्रभावः। वार्ताकारोऽहं डॉक्टर योगेन्द्र कुमार शर्मा। सम्पन्नमिदं कार्यक्रमं पुनः मिलामः।